अभिवादये अहमस्मि मुनिराज पाठकः अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेस्मिन् अथ वार्ताः प्रधानमंत्री नरेंद्र मोदी यह वाराणसीं संप्राप्य एकत्र सहस्राधिकान् दिव्यांगान् विविधोपायनैः सत्कृतवान् अपरत्र महामना इत्याख्य विशिष्ट रेलयानस्यापि प्रारंभं विहितवान् असौ स्वीय राजनीतिक विपक्षिणां संतर्जनेन सह दिव्यांगान् प्रति सामाजिक विचार परिवर्तनाय अपि प्रार्थनां विहितवान् वाराणसी यात्रायाः पश्चात् प्रधानमंत्री लखनऊ नगरं संप्राप्तः तत्र च तेन विद्युत् त्रिचक्रिका वितरणं विहितं तत्र च तेन वेमुला रोहितस्य आत्महत्या प्रकरण विषये खिन्नतां प्रदर्श्य युवानः संघर्षशीलाः भवितुं बाबासाहेब अम्बेडकरं च प्रेरणाभूतं कर्तुं प्रेरिताः संयुक्त राष्ट्रस्य आर्थिक सामाजिक परिषदः सप्तति वर्ष पूर्त्यवसरे दृश्य माध्यमिकेन संदेशेन इयं परिषद प्रधानमन्त्रिणा संबोधिता अत्र तेन निगदितं यत् वैश्विक निर्धनता मानवीय सौविध्यादीनां अभावं यावत् परिषदीयं प्रासंगिकी स्थास्यति संप्रति द्रुतवार्ताः प्रधानमन्त्रिणा नरेन्द्र मोदिना विपक्षः वचोबाणैः सन्तर्जितः यदसौ नित्यं नूतनान् विवादविषयान् संसृज्य निर्धनान् दलितान् साहाय्यवञ्चकांश्च प्रति प्राशासनिकीं संलग्नतां क्षीणं कर्तुं प्रयतते राष्ट्रपति प्रणव मुखर्जी बेटी बचाओ बेटी पढ़ाओ इत्याख्य योजनायाः प्रथम वर्ष पूर्त्यवसरम् उद्दिश्य राष्ट्रपति भवने विशिष्टोपलब्ध्यर्जिकाः शतसंख्याक महिलाः द्विप्रहर भोजन गौरवेण अन्वितवान् इमाः महिलाः महिला बाल विकास मन्त्रालयेन सामाजिकान्तर्जालतन्त्र साहाय्येन चिताः हैदराबाद केन्द्रीय विश्वविद्यालयीय शोधछात्रस्य विमुला रोहितस्य आत्महत्या प्रकरणमभिलक्ष्य परिस्थितिं सर्वतथ्यं च समग्रतो अन्वेष्टुं केन्द्र प्रशासनेन न्यायिकायोगः एकः संघटनीयः इति निर्णीतं विश्वविद्यालय प्रशासनं रोहितस्य परिजनेभ्यः 8 लक्ष रूप्यकाणां साहाय्यम् उद्घोष्टवान् गणतंत्र दिवसावसरमुद्दिश्य दिल्ल्यां सुरक्षा व्यवस्था विशेषतः सुदृढीभूता रक्षकान् अतिरिच्य विशिष्टारक्षिबलमपि एतदर्थं प्रतिबद्धम् एतन्मध्ये राष्ट्रीय गुप्तचराभिकरणेन 14 संख्याकाः संदिग्धातङ्कवादिनो निगृहीताः अल्पसंख्याकानां अलीगढ़ मुस्लिम विश्वविद्यालयः इति बहुधा एवं वादमुद्दिश्य भाजपादलेन स्पष्टीकृतं यदनेन धर्माधृताः भावनाः प्रयुज्य जनाः दिग्भ्रमीक्रियन्ते परं विषयोऽयं न हि राजनीत्यनुगुणम् अपि च संविधानदिशा केन्द्रीयसंस्थानानां धर्मनिरपेक्षस्वरूपाधारेण द्रष्टव्यः अन्ताराष्ट्रिय मुद्राकोषात् परं संयुक्तराष्ट्रेणापि वैश्विकार्थिकी परिस्थितिः परिदृश्यं च इत्याख्ये स्वीय प्रतिवेदने अग्रिमवर्षद्वयं यावत् भारतीयार्थव्यवस्थायाः विकासप्रतिशतं 7.5% यावत् क्षिप्रगतियुक्तं स्थास्यति इति अन्वमीयत मिस्रदेशस्य गिजाक्षेत्रस्थ पिरामिड स्थापत्यानि निकषा इस्लामिक स्टेट्स् इत्यातङ्कि गुल्मेन 10 जनाः हताः अपरत्र सोमालियायाः प्रसिद्धभोजनालये आतङ्कवाद्याक्रमणे 20 जनाः अल् शबाब इत्याख्य आतङ्कवादिसङ्घटनविहितस्फोटनेन मारिताः भारतस्य पीवी सिन्धुना के श्रीकान्तेन च मलेशिया मास्टर्स ग्रांप्री गोल्ड इत्याख्य बैडमिंटन प्रतियोगितायाः उपान्त्यचक्रे प्रवेशः अवाप्तः ऑस्ट्रेलिया ओपन टेनिस स्पर्धायाः 5मे दिवसे महिलावर्गे शारापोवा सेरेना विलियम्स अथ च पुरुषवर्गान्तर्गतं जोकोविच फेडररौ स्वीय स्पर्धां विजित्य अग्रे वर्धितवन्तः ऑस्ट्रेलिया भारतयोर्मध्ये 5 दिवसीय श्रृंखलायाः अंतिमा स्पर्धा अद्य सिडनी नगरे भविता यदि अद्यापि भारतीय दलं पराजितं तर्हि दलानां मानस्तरे अधःपतनं तस्य सुनिश्चीयते डीडी न्यूज दर्शकाः ज्ञाप्यन्ते यत् अद्य सायं 7:30 वादने वार्तावली इति साप्ताहिक संस्कृत पत्रिका कार्यक्रमस्य प्रसारणं नूनमेव विलोकयन्तु एतस्य पुनः प्रसारणं बुधवासरे अपराह्णे 3:30 वादने भविष्यति भ्रूमहे प्रेमतः भारतं भारतं भाव्यतां सन्ततम् अयमेव दिवसः गणतन्त्रदिवसत्वेन घोषितः वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्